यदुपागुष्वग्राः उपागुष्वर्यते उपागुंशुरित्युपागुंशुः यदुपागुष्वग्राः उपागुष्वग्राग्रहाः उपागुष्वग्रायित्युपागुंशो अग्राः ग्रहा गृह्यन्ते गृह्यन्ते प्राणम् प्राणमेव प्राणमिति प्राणम् एवानो अनुप्रयन्ति यन्त्यरुणः अरुणोः औपवेशिः औपवेशिः प्रातः सवने औपवेशिरित्यौपवेशिः प्रातः सवन एव प्रातः सवन इति प्रातः सवने एवाहम् अहं यज्ञम् यज्ञगुंसम् स्थापयामि स्थापयामि तेन तेन ततः ततः सर्गस्थितेन सर्गस्थितेन चरामि सर्गस्थितेनेति संस्थितेन चरामीति अष्टौ कृत्वा कृत्वोऽग्रे अग्रेभिः अभिशृणोति शृणोत्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रम् गायत्रम् प्रातः सवनम् प्रातः सवनम् प्रातः सवनम् प्रातः सवनमिति प्रातः सवनम् प्रातः सवनमेव प्रातः सवनमिति प्रातः सवनम् एवमेन तेनाप्नोति आप्नोत्येकादश एकादश कृत्वा कृत्वा द्वितीयम् द्वितीयमेकादशाक्षरा एकादशाक्षरा दृष्टुपे एकादशाक्षरेत्येकादश अक्षरा दृष्टुप्त्रैष्टुभम् त्रैष्टुभम् माध्यन्दिनम् माध्यन्दिनको सवनम् सवनम् माध्यन्दिनम् माध्यन्दिनमेव एव सवनम् सवनम् तेन तेनाप्नोति आप्नोति द्वादश द्वादश कृत्वा कृत्वस्तृतीयम् तृतीयमेकादशाक्षरा द्वादशाक्षरा जगति द्वादशाक्षरेति द्वादश अक्षरा जगति जागतम् जागतम् तृतीयसवनम् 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 तृतीयसवनमिति तृतीयसवनम् तृतीयसवनमेव तृतीयसवनमिति तृतीयसवनम् एवमेन तेनाप्नोति आप्नोत्येताम् एतागुह वावसा
यज्ञस्य सर्गस्थितिम् सर्गस्थितस्य स्कन्दति सर्गस्थितस्येति संस्थितस्य स्कन्दत्यथो अथो खलो अथो यत्यथो खल्वाहुः आहुर्गायत्री स्थितिमुवाच सर्गस्थितिमिति संस्थितिम् उवाच स्कन्दाय अस्कन्दायास्कन्नम् अस्कन्नगुं हि हीयते तद्यज्ञस्य यज्ञस्य सर्गस्थितस्य सर्गस्थितस्य स्कन्दति सर्गस्थितस्येति संस्थितस्य स्कन्दत्यथो अथो खलो अथो यत्यथो खल्वाहुः आहुर्गायत्री गायत्री वाव प्रातः सवने प्रातः सवनेन प्रातः सवन इति प्रातः सवने नातिवादे अतिवाद इति अतिवाद इत्यतिवादे इत्यनतिवादुकः अनतिवादुकयेनम् अनतिवादुक इत्यनतिवादुकः एनम् भ्रातृव्यः भ्रातृव्यो भवति भवति यः य एवम् वेद वेद तस्मादष्टावष्टौ अष्टावष्टौ कृत्वा अष्टावष्टावित्यष्टौ अष्टौ कृत्वाभिषुद्ध्यम् अभिषुद्ध्यम् ब्रह्मवादिनः अभिषुद्ध्यमित्यभिषुद्ध्यम् ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किं पवित्रः पवित्रवन्तोऽन्ये पवित्रवन्त इति पवित्रवन्तः अन्ये ग्रहाः ग्रहा गृह्यन्ते गृह्यन्ते किं पवित्रः किं पवित्रमुपागुंसुः किं पवित्र इति किं पवित्रः उपागुंसुरिति उपागुंसुरित्युपागुंसुः इति वाक्पवित्रः वाक्पवित्र इति वाक्पवित्र इति वाक् पवित्रः इति ब्रूयात् ब्रूयाद्वाचः वाचस्पतये पदये पवस्व पवस्व वाजिन्ने वाजिन्निति इत्याह वाचा वाचैव एवैनम् एनम् पवयति पवयति वृष्णः वृष्णो अगुंशोभ्यामिति अगुंशोभ्यामित्यगुंशोभ्याम् इत्याह आह वृष्णः वृष्णो हि ह्येतौ एतावगुंसो अगुंसूयौ अगुंसो इत्यगुंसो यौ सोमस्य गभस्तिपूतः गभस्तिपूत इति गभस्तिपूतः इत्याह आह गभस्तिना हि ह्येनम् पवयति
पवयति देवः देवो देवानां पवित्रम् पवित्रमसि असीति इत्याह आह देवः देवो हि ह्येष सन् देवानां पवित्रम् पवित्रं येषां भागः भागोऽसि असि तेभ्यः तेभ्यस्त्वा त्वेति इत्याह आह येषां हि ह्येषः एष भागः भागस्तेभ्यः तेभ्य एनं गृह्णाति स्वाङ्कृतोऽसि असीति इत्याह आह प्राणमेव प्राणमिति प्राणम् एव स्वमकृत मधुमतीर्नः मधुमतीरिति मधुमतीः नैषः कृधीति इत्याह सर्वमेव अस्माकम् इदग्स्वदयति विश्वेभ्यस्त्वा त्वेन्द्रियेभ्यः इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्य इत्याह आहोभयेषु उभयेष्वेव एव देवमनुष्येषु प्राणान् देवमनुष्येष्विति देवमनुष्येषु प्राणान् दधाति प्राणानिति प्राणान् दधाति मनस्त्वा त्वाष्टो अष्टिति इत्याह मन एवाश्नुते अश्नुतभू अन्तरिक्षमनो अन्विः इति इत्याह अन्तरिक्षदेवत्यो अन्तरिक्षदेवत्य इत्यन्तरिक्षदेवत्यः हि प्राणः प्राणस्वाहा प्राणविति प्राणः स्वाहा त्वा सुभवः सूर्याय सुभव इति सोभवः सूर्यायेति इत्याह आह प्राणाः प्राणा वै प्राणादिति प्राणाः वै स्वभवसो देवाः स्वभवस इति स्वभवसः देवास्तेषु तेष्वेव एव परोक्षं जुहोति परोक्षमिति परोक्षम् जुहोति देवेभ्यस्त्वा मरीचिपेभ्यः मरीचिपेभ्यः इत्याह आहादित्यस्य वै रश्मयः रश्मयो देवा मरीचिपास्तेषाम् मरीचिपा इति मरीचिपाः तेषाम् तद्भागधेयम्
भागधेयन्तान् भागधेयमिति भागधेयम् तामेव एव तेन प्रीणाति यदि कामयेत वर्षुकः पर्जन्यः स्यादिति इति नीचा हस्तेन निमृज्यात् दृष्टिमेव नियच्छति यदि कामयेतावर्षुकः अवर्षुकः स्यादिति इत्युत्तानेन उत्तानेनेत्युत्तानेन निमृज्यात् दृष्टिमेव उद्यच्छति अभिचरेदमुम् अभिचरेदित्यभिचरेत् अमुञ्जहि जह्यः अथ त्वा होष्यामीति ब्रूयादाहुतिमेव आहुतिमित्याहुतिम् एनम् प्रेप्सन् हन्ति प्रेप्सन्निति प्रईप्सन् हन्ति यदि दूरे स्यादा तमितोस्तिष्ठेत् प्राणमेव प्राणमिति प्राणम् एवास्य अस्यानुगत्य हन्ति अनुगत्येत्यनुगत्य हन्ति यदि अभिचरेदमुष्य अभिचरेदित्यभिचरेत् अमुष्य त्वा प्राणे साधयामि प्राणेति प्राणे साधयामीति इति साधयेत् असन्नो वै प्राणः प्राणमिति प्राणः प्राणमिति प्राणम् एवास्य साधयति षड्भिरगुंशुभिः षड्भिरिति षड्भिः अगुंशुभिः पवयति अगुंशुभिरित्यगुंशुभिः पवयति षड्वै ऋतवः ऋतुभिरेव ऋतुभिः एनम् पवयति त्रिः पवयति त्रयः इमे लोका येभिरेव एवैनम् लोकैः पवयति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात्रयः पशूनाम् हस्तादाना इति हस्त आदानाः इति उपाहुंशु हस्तेन उपाहुंशुमित्युपाहुंशुम्
हस्तेन विगृह्णाति विगृह्णाति तस्मात् विगृह्णाति विगृह्णाति तस्मात् त्रयः पशूनाम् हस्तादानाः पुरुषः हस्तादाना इति हस्तादानाः पुरुषो हस्ती मर्कटः मर्कट इति मर्कटः देवा वै यज्ञे अकुर्वत तदसुराः असुरा अकुर्वत ते देवा उपागुंसौ यज्ञम् उपागुंसादित्युपागुंसौ यज्ञम् सर्गस्थाप्यमपश्यन् सर्गस्थाप्यमिति संस्थाप्यम् अपश्यन्तम् तमुपागुंसौ उपागुंसादित्युपागुंसौ समस्थापयन् अस्थापयन्ते ते सुराः असुरा वज्रमुद्यत्य देवाः उद्यत्येत्युदयत्य देवानभि अभ्यायन्त आयन्तते ते देवाः देवाबिभ्रतः बिभ्रत उपाधावन् अधावन्तान् तानिन्द्रः इन्द्रोऽन्तर्यामेन अन्तर्यामेनान्तः अन्तर्यामेनेत्यन्तः यामेन अन्तर्धत्त तदन्तर्यामस्य अन्तर्यामस्यान्तर्यामत्वम् अन्तर्यामस्येत्यन्तः यामस्य अन्तर्यामत्वं यते अन्तर्यामत्वमित्यन्तर्यामत्वम् यदन्तर्यामः अन्तर्यामो गृह्यते अन्तर्याम इत्यन्तः यामः गृह्यते भ्रातृव्यानेव तद्यजमानः यजमानोऽन्तः अन्तर्धत्ते धत्तेऽन्तः अन्तस्ते ते दधामि द्यावा पृथिवी अन्तः द्यावा पृथिवी अन्तरो पूर्वान्तरिक्षम् अन्तरिक्षमिति इत्याह आहैभिः येभिरेव लोकैः यजमानो भ्रातृव्यानन्तः अन्तर्धत्ते ते देवाः अमन्यन्तेन्द्रः इन्द्रो वै वा अभोद्यत् यद्वयम् वयगस्मः स्म इति ते ब्रुवन् अब्रुवन्मघवन्नो मघवन्निति मघवन् अनुनः न आभज भजेति इति सजोषा देवैः सजोषा देवैरवरैः अवरैः परैश्च चेति इत्यादीते अब्रवीद्ये ये चैव एव देवाः परे ये चावरे अवरे तान् उभयान्
अन्वा भजत् सजोषाः अन्वा भजदित्यनो आभजत् सजोषा देवैः सजोषा इति सजोषाः देवैरवरैः अवरैः परैः परैश्च चेति इत्याह आह ये च चैव एव देवाः देवाः परे परे ये च चावरे अवरे तान् उभयान् अन्वा भजति अन्वा भजत्यन्तर्यामे अन्वा भजतीत्यनो आभजति अन्तर्यामे मघवन् अन्तर्याम इत्यन्तः यामे मघवन्मादयस्व मघवन्निति मघवन् मादयस्वेति इत्याह यज्ञादेव एव यजमानम् नान्तः अन्तरेति येत्युपयाम गृहीतः उपयाम गृहीतोऽसि उपयाम गृहीत इत्युपयाम गृहीतः असीति इत्याह आहापानस्य अपानस्य धृत्ये अपानस्येत्यपानस्य धृत्यै यदुभौ उभावपवित्रौ अपवित्रौ गृह्येयाताम् प्राणमपानः प्राणमिति प्राणम् अपानो नो अपानित्यपानः अनुनि न्यच्छेत् प्रमायुकः प्रमायुकस्यात् प्रमायुक इति प्रमायुकः स्यात् पवित्रवानन्तर्यामः पवित्रवानिति पवित्रवान् अन्तर्यामो गृह्यते अन्तर्याम इत्यन्तः यामः गृह्यते प्राणापानयोर्विधत्यै प्राणापानयोरिति प्राण अपानयोः विधत्यै प्राणापानो विधत्यादिति विधत्यै प्राणापानो वै प्राणापानाविति प्राण अपानो वा एतौ यदुपायस्वन्तर्यामौ उपायस्वन्तर्यामौ यानः उपायस्वन्तर्यामादित्युपागुंसो अन्तर्यामो ज्ञान उपागुंसो सवनः ज्ञान इति विअनः उपागुंसो सवनोऽयम् उपागुंसो सवन इत्युपागुंसो सवनः यं कामयेत प्रमायुकः प्रमायुकस्यात् प्रमायुक इति प्रमायुकः स्यादिति इत्यसर्गस्पृष्टौ असर्गस्पृष्टौ तस्य असर्गस्पृष्टावित्यसंस्पृष्टौ तस्य साधयेत् ध्यानेनैव ध्यानेनेति अनेन एवास्य अस्य प्राणापानौ प्राणापानाविति प्राण अपानो विच्छिनत्ति ताजये प्रमीयते यं कामयेत सर्वमायुः आयुर्यादिति सर्गस्पृष्टौ तस्य सर्गस्पृष्टाविति संस्पृष्टौ तस्य साधयेत् ध्यानेनैव ध्यानेनेति अनेन एवास्य अस्य प्राणापानौ
प्राणापानाविधि प्राण अपानो सन्तनोति तनोति सर्वम् सर्वमायुः आयुरेति एतीत्येति वाग्वै वा एषः ऐन्द्रवायवः ऐन्द्रवायवो यत् ऐन्द्रवायव इत्यैन्द्रवायवः यदैन्द्रवायवाग्राः ऐन्द्रवायवाग्राग्रहाः ऐन्द्रवायवाग्रा इत्यैन्द्रवायवाग्राः ग्रहा गृह्यन्ते गृह्यन्ते वाचमेव एवानो अनुप्रयन्ति यन्ति वायुम् देवाः ब्रुवन् सोमो राजानगो हनामेति इति सः सोऽब्रवीत् अब्रवीद्वरम् वृणै मदग्रा एव मदग्रा इति मदग्राः एव भोग्रहाः ग्रहा गृह्यान्ता इति तस्मादेन्द्रवायवाग्राः ऐन्द्रवायवाग्राग्रहाः ऐन्द्रवायवाग्रा इत्यैन्द्रवायवाग्राः ग्रहा गृह्यन्ते तमग्नन् सः सोऽभूयते अभूयतं तं देवानाम् उपाधृष्टवन् अधृष्टवन्ते ते वायुमब्रुवन्निमन्नः न स्वदयेति इति सः सोऽब्रवीत् वरम् वृणे मद्देवत्यान्येव मद्देवत्यानीति मद्देवत्यानि एव वः पात्राण्युच्यन्ता इति तस्मात् नानादेवत्यानि सन्ति नानादेवत्यानीति नानादेवत्यानि सन्ति वायव्यानि उच्यन्ते तमेभ्यो वायुरेव अस्वदयत्तस्मात् यद्भूयति तत्प्रभाते प्रभाते विसजन्ति वायुः हि तस्य पवलिता स्वदयिता तस्य विग्रहणम् विग्रहणमिति विग्रहणम् अविन्दन् सा विधिः अब्रवीत् वरम् अथ मया गृह्णेध्वम् मद्देवत्या एव मद्देवत्या इति मद्देवत्याः एव वः सोमाः सन्नाहन् असन्निधि इत्युपयामगृहीतः उपयामगृहीतोऽसि उपयामगृहीतः असीति इत्याह आहादिदेवत्यास्तेन अतिदेवत्या इत्यदिति देवत्याः
तेन यानि यानि हि दारुमयाणि दारुमयाणि पात्राणि दारुमयाणीति दारुमयाणि पात्राण्यस्यै अस्यै तानि योनेः सम्भूतानि सम्भूतानि यानि सम्भूतानीति सम्भूतानि यानि मृण्मयानि मृण्मयानि साक्षात् मृण्मयानीति मृण्मयानि साक्षात्तानि साक्षादिति साक्षात् तान्यस्यै अस्यै तस्मादेवम् एवमाह वाक् वै पराची पराच्यव्याकृता अव्याकृता वदत् अव्याकृतेत्यपि आकृताः अवदत्ते ते इन्द्रमब्रुवन्निमान्नः नो वाचं व्याकुर्विधि आकुरु इति सः सोऽब्रवीत् वरं वृणे मह्यं चैव एवैषः एष वायवे च सः गृह्याता इति तस्मादैन्द्रवायवः सः ऐन्द्रवायव इत्यैन्द्रवायवः सः गृह्यते तामिन्द्रः इन्द्रो मध्यतोऽवक्रम्य अवक्रम्येत्यवक्रम्य व्याकरोत् तस्मात् व्याकरोदिति आकरोत् तस्मादियम् इयं व्याकृता वाक् व्याकृतेति आकृता वागुज्यते तस्मात् सकृदिन्द्राय मध्यतो गृह्यते द्विर्वायवे द्वौ हि सः सवरौ वराववृणीत अवृणीतेत्यवृणीत मित्रं देवा अब्रुवन् सोमकं राजानगं हनामेति इति सः सोऽब्रवीन् अहं सर्वस्य वै अहं मित्रमस्मि इति तमब्रुवन् हनामैव एवेति इति सः सोऽब्रवीत् वरं वृणे पयसैव एव मे सोमग् श्रीणन्निति तस्मात् मैत्रावरुणं पयसा मैत्रावरुणमिति मैत्रावरुणं पयसा श्रीणन्ति तस्मात् अक्रामन् मित्रः सन् क्रूरमः अकरिली इति क्रूरमिव खलु वै वा एष करोति यः सोमेन यजते तस्मात् पशवोप अपक्रामन्ति यत्
मैत्रावरुणम् मैत्रावरुणम् पयसा मैत्रावरुणमिति मैत्रावरुणम् पयसा श्रीनाति श्रीनाति पशुभिः पशुभिरेव पशुभिरिति पशुभिः एव तन्मित्रम् मित्रौ समर्थयति समर्थयति पशुभिः समर्थयतीति समर्थयति पशुभिर्यजमानम् पशुभिरिति पशुभिः यजमानम् पुरा पुरा खलु खलु वावैवम् एवम् मित्रः मित्रो वेद अवेदप अपमत् मत्क्रूरम् क्रूरम् चक्रुषः चक्रुषः पशवः पशवः क्रमिष्यन्तीति इति तस्मादेवम् एवमवृणीत अवृणीत वरुणम् वरुणम् देवाः देवा अब्रुवन् त्वया अगुंसभुवा सोमम् अगुंसभुवेत्यगुंसभुवा सोमगो राजानगो हनामेति सः अब्रवीद्वरम् वरम् वृणे मह्यम् चैव एवैषः येन मित्राय च सह गृह्याता इति तस्मान् मैत्रावरुणः सह मैत्रावरुण इति मैत्रावरुणः सह गृह्यते तस्मात् राज्ञा राजानमगुंसभुवा घ्नन्ति अगुंसभुवेत्यगुंसभुवा घ्नन्ति वैश्यम् शूद्रेण शूद्रम् न वै इदम् आसीदव्यावृत्तम् अव्यावृत्तमित्यपि आवृत्तम् ते मित्रावरुणाविति मित्रावरुणौ अब्रुवन्निदम् इदन्नः नौमि वासयतमितौ तावब्रूताम् वरम् ऋणावहै एक एवावत् आवत्पूर्वः पूर्वोग्रहः ग्रहो गृह्याता इति तस्मादैन्द्रवायवः पूर्वः ऐन्द्रवायव इत्यैन्द्रवायवः पूर्वो मैत्रावरुणात् गृह्यते मैत्रावरुणादिति मैत्रावरुणात् गृह्यते प्राणापानो हि प्राणापानाविति प्राण अपानो ह्येतो यदुपागस्वन्तर्यामो मित्रः उपागस्वन्तर्यामावित्युपागुंसो अन्तर्यामो मित्रोः अजनयद्वरुणः वरुणो रात्रिम् ततो वै इदम् औच्छद्यते मैत्रावरुणो गृह्यते मैत्रावरुण इति मैत्रा
महाज्ञेयम् विश्वात्मानम् परायणम् नारायण परो ज्योतिरात्मा नारायणः परः नारायण परम् ब्रह्म तत्त्वन्नारायणः परः नारायण परो ध्याता ध्यानम् नारायणः परः यच्चकिञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेन्दम् विश्वशम्भुवम् पद्मकोशप्रतीकाशकम् हृदयम् चाप्यधोमुखम् अधो नित्याविलस्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगम् शिलाभिस्तुलम् भक्त्याघोषसन्निभम् तस्यान्ते सुशिलगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्जुर्विश्वतो मुखः सोऽग्रभग्विभजन् तिष्ठन्नाहारमजरः कविः सूर्यगोर्ध्वमधः शायीरश्मयस्तस्य सन्ततः सन्तापयति स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा नीयोर्ध्वाव्यवस्थितः नीलतो यतमध्यस्थात् विद्युल्लेखे मभास्वरः नीवालशोकवर्तन्मे पीताभास्वत्यरूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराय नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ॐ कामकाय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्